पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयम् व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बत्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिम् యత్కృపాతమహం వందే పరమానందమాధవం జై శ్రీరామండి ఇప్పుడు మనం భగవద్గీత రెండవ అధ్యాయం సాంఖ్యయోగంలోని యాభై ఏడవ శ్లోకాన్ని నేర్చుకుందాం ఇప్పుడు ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండుసార్లు చెప్తానండి మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి यः सर्वत्रा नभिस्नेहः नभिस्नेहः तत्तत् तत्तत् प्राप्य प्राप्य सुभासुभम् सुभासुभम् नाभिनन्दति नाभिनन्दति न ना द्वेष्टि नद्वेष्टि तस्य प्रज्ञा तस्य प्रज्ञा प्रतिष्ठिता प्रतिष्ठिता इकड़ा यह सर्वत्र अनबिस्ने हा सर्वत्र अनबिस्ने हा यह सर्वत्र नबिस्ने हा हा, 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 हा आउट

तत्तत्प्राप्य तत्तत्प्राप्य शुभासुभम् शुभासुभम् नाभिनन्दति नाभिनन्दति न द्वेष्टि न द्वेष्टी तस्य प्रज्ञा तस्य प्रज्ञा प्रतिष्ठिता ప్రతిష్ఠిత ఇప్పుడు ఈ శ్లోకాన్ని ఒక్కొక్క లైను నేను రెండు సార్లు చెప్తానండి ఇది కూడా మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి తత్ प्राप्य शुभाशुभम नाभिनंदति नद्वेष्टि नाभिनंदति नद्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता इपुडु मल्ली यस्सर्वत्रानभिस्नेहः यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टी नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता తస్య ప్రజ్ఞా ప్రతిష్ఠితా ఇప్పుడు ఈ శ్లోకాన్ని నేను ఇరవై ఒక్కసార్లు చెప్తానండి మీరు కూడా నాతో పాటు చెప్పండి యస్ సర్వత్రానభి స్నేహః తత్ తత్ ప్రాప్్య సుభా సుభం నా తస్య ప్రజ్ఞా ప్రతిష్ఠితా यः सर्वत्रानभिस्नेहः तत्तत्प्राप्यशुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रा नभिस्नेहः तत्तत्प्राप्यशुभाशुभम् नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्यशुभाशुभम् नाभिनन्दति न तस्य प्रज्ञा प्रतिष्ठिता यः ति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यस्सर्वत्रानभिस्नेहः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्यशुभासुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य सुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्प्राप्य सुभाशुभं नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य सुभाशुभं नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता ఇప్పటి వరకు మనం భగవద్గీత రెండవ అధ్యాయం సాంఖ్యయోగంలోని యాభై ఏడవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి యాభై ఎనిమిదవ శ్లోకంతో మళ్ళీ కలుద్దాం ఈ భగవద్గీత తెలుగు ఛానల్ని ఇప్పటి వరకు సబ్స్క్రైబ్ చేసుకొని వారు సబ్స్క్రైబ్ చేసుకోండి ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి జై శ్రీరామ్